कर्मणः प्रारभ्यति। यदा अर्जुनः कर्मणः दूरं गत्वा संन्यासं नेतुम् इच्छत् तदा तत्र उपस्थितः सारथिरूपेण उपस्थितः भगवान् श्रीकृष्णः अतीव प्रतिक्रियां प्रकटितवान्। महाभारतयुद्धक्षेत्रे आत्मीयस्वजनान् दृष्ट्वा स दुःखेन म्रियमाणः सञ्जातः। अर्जुनस्य इमाम् अवस्थां दृष्ट्वा श्रीकृष्णः अतीव चिन्तितः सञ्जातः। भगवान् श्रीकृष्णः अनुभूतवान् यत् अर्जुनः कर्मणः गूढरहस्यं नो बोद्धुं पारयति। क्षत्रियभावेन युद्धकरणं तस्य कर्तव्यमेव इति स नो बद्धुं पारयति। अस्मात् कारणात् स कर्मयोगम् अर्जुनम् उपदिष्टवान्। अस्मात् परं निष्कामकर्मयोगः संसारे अस्मिन् प्रचलितः सञ्जातः। संसारी नरः चिन्तयति यत् संसारबन्धनात् अस्माकं मुक्ति नास्ति, परन्तु श्रीमद्भगवद्गीता ईशावास्य उपनिषत् इति ग्रन्थद्वयम् अस्मान् सर्वान् कथयन्ति यत् निष्कामकर्मयोगेन सर्वसिद्धिः भवति, संसारचक्रात् मुक्तिः च सञ्जायते। याज्ञवल्क्यमहर्षिः ईशावास्य उपनिषदः तत्त्वं शुक्लयजुर्वेदे सङ्गृहीतवान्। गीतायां भगवान् श्रीकृष्णः अर्जुनाय निगदितवान्, उवाच च इमं विवस्वते योगम् प्रक्तवान् अहमव्ययम्, विवस्वान् मनवे प्राहो मनोरिक्ष्वाकवे अब्रवीत्। कर्मयोगस्य तत्त्वम् अतीव प्राचीनं, गीतायां श्रीकृष्णेन निगदितमस्ति, एवं परम्परा प्राप्तं राजश्रयो विदुः। स कालेनेह महता योगः नष्टः परन्तपः। इदं तत्त्वम् अतः परं नष्टं सञ्जातं, जनाः कर्मणा महत्त्वं विस्मृतवन्तः, कर्मयोगः पुनः न तिष्ठति। जनाः सामान्यकर्म भोगाभिमुखी अकुर्वन्। कर्मशब्देन गृहस्थधर्म कुटुम्बपालनं सांसारिकसुखभोग इति जनाः अवगतवन्तः। धनम् अर्जयित्वा स्वपरिवार निर्वहणं नीत्वा सुखं संभोगं विविधा कामना वासनाः पूरयितुं ते सर्वे मनुष्याः सततं चेष्टितवन्तः। कर्म एतादृशं तत्त्वं शक्ति च यत् मनुष्यं पापपङ्के निमज्जयन् जन्ममरणबन्धने तु पातयित्वा नर्कगतिं कारयति। मनुष्य नर्कं याति। दूषितं मनः, दूषिता चिन्ता, दूषिता वासना, दुर्भाषा, दुष्कर्म कारणात् जगति अस्मिन् कियान् युद्धः, कियान् रक्तपातः, तस्य कलनां कर्तुं न पार्यते। मनुष्यस्य इतिहासः एतेषां कर्म अपकर्म दुष्कर्म इत्यादीनां लिखिता वार्ता एव। अपरपक्षे कर्मणा सत्प्रयोगं कृत्वा बुद्धः, महावीरः, गान्धीमहोदयः इत्यादयः महापुरुषाः सञ्जाताः। कर्मणयं वर्णना धर्मग्रन्थ पुराण इतिहासेषु दृश्यते। भर्तृहरिणा ज्ञानं संलक्ष्य स्वस्य वैराग्यशतके अतीवचारुतया वर्णितमस्ति, ज्ञानं सतां मानमनामदादिनाशनं केषाञ्चिदेति मदमानकारणं, स्थानं विविक्तं यतीनां विमुक्तये, कामातुराणं अतिकामकारणम्। श्रीचैतन्यगृहस्थान् आश्वस्य कथितवान्, प्रोत्साहितवान् च यथा ते हरिस्मरणं नाम सङ्कीर्तनं करिष्यन्ति, अनेन ते ईश्वराभि
मुखम ईश्वर ईश्वराभिमुखिशन अग्रे सरिष्यन्तीत्यर्थम श्री चैतन्य अतीव सुंदर भावेन सांसारिक जनान उद्बोधितवान। मा गुरु माचर झोल युवती नारी कोल बोल हरि बोल बोल हरि बोल बोल हरि बोल। अस अयमेव आशय हे मनुष्य गृहम संसारम च कुरु मत्स्यादिकम भक्षणम कुरु तथापि हरि नाम संकीर्तनम कुरु। श्री चैतन्य सुचारुतया अतीव सुंदर भावेन ज्ञातवान जत गृहस्थान जदि अकस्मात् वैराग्य विषयम कथयिष्यामि तर्हि ते भ्रमितः भविष्यन्ति। अतः स अकथयत् संसारेऽस्मिन् सर्वं कुरु परन्तु हरिनामस्मरणम् अवश्यमेव अस्माभिः सततं करणीयं। गृहे स्थित्वा हरिनाम संकीर्तन संकीर्तनेन क्रमशः जनाः वैराग्यिनः भविष्यन्ति। तेषां मनसि वैराग्यभावः त्यागभाग आगमिष्यति इति तस्य विश्वास आसीत्। यतः कलौ भगवत् नामस्मरणस्य अपूर्वं महिमा वर्तते इति सर्वे विद्वांसः स्वीकुर्वन्ति। श्रीमद्भगवद्गीतायां कर्मसिद्धान्त अतीव रोचकतया शैल्या प्रतिपादित अस्ति। किं कर्म किं अकर्मेति कवयप्यत्र मोहिताः तत्ते कर्म प्रवक्ष्यामि यज्ञन्त्वामख्यसे अशुभात् कर्मण ह्यपि बोद्धव्यं बोद्धव्यं च विकर्मणः अकर्मणश्च बोद्धव्यं गहना कर्मणो गतिः कर्मण्यकर्म यो पश्येत् कर्मणीयो कर्म यः स बुद्धिवान् मनुष्येषु स युक्तः कृत्सुकर्मकृत् त्यक्त्वा कर्मफलाशङ्ग नित्यतृप्तनिराश्रय कर्मण्यभिप्रवृत्तोऽपि नैव किञ्चित् करोति स अनाश्रितः कर्मफलं कार्यं कर्म करोति यः स्वसन्न्यासी च योगी च न निराग्नि न चक्रियः। ईशावास्य उपनिषदः प्रथमश्लोके शान्तिमन्त्रस्य व्याख्यानेन ज्ञानकथा निगद्यते च। ये ज्ञान योगायः अक्षमः तेषां कृते कर्मयोगस्य उपस्थापनं तत्रैव द्वितीयश्लोके क्रियते महर्षिणा। ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ॐ शान्तिः शान्तिः शान्तिः। वन्दे श्रीगुरुपरम्पराम् ॐ।